श्री वृंदावन बिहारी लाल की जय। आइए हम और आप सभी मिलकर के श्रीमद् भागवत जी के प्रथम स्कंद के चतुर्थ अध्याय में प्रवेश करते हैं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। व्यास उवाच इति ब्रवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः श्रुतं बभ्रशः शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभाग वदनो वदतां वर कथां भागवतीं पुण्यां यदाह भगवान् शुकः। कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहितां मुनिः। तस्य पुत्रो महायोगी समुद्रिग्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढो इवेयते। दृष्ट्वा नुयान्तं ऋषिमात्मजमप्यनग्नं देव्योर्या परिदधुर्नसुतस्य चित्रम्। तदवीक्ष्य पृच्छति मुनौ जगतोस्तवास्ति स्त्रीपुंभिदा न तु सुतस्य विवेक्तदृष्टेः। कथमालक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलान् उन्मत्तमूकजडवद्विचरन् गजसावये। कथं वा पाण्डवेयस्य राजर्षिर्मुनिना सह संवादः समभूत्तात यत्रैषा सात्वती श्रुतिः। स गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थी कुर्वस्तदाश्रमम्। अभिमन्यो श्रुतं सूत प्राहुर्भागवतोत्तमम् तस्य जन्ममाश्चर्यं कर्माणि च गणैहिनः। स सम्राट् कश्यपो हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गाया मनादृत्यादिराश्रियं नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीयधनानि शत्रवः। कथं स वीरः श्रियमङ्गदोस्त्यजां यो वै शतो सृष्टुमहोषः सुवी। शिवाय लोकस्य भवाय भूतये या उत्तमस्य लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कलेवरम्। तत्सर्वं नः समाचक्षो पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र शान्तशात्। सूत उवाच द्वापरे शमनुप्राप्ते तृतीये युगपर्यये जातः पराशरादियोगी वासव्यां कलया हरेः। स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदिते रविमण्डले। परावरज्ञः स ऋषिः कालेनाव्यक्तरं हसा योगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे। भौतिकानां च भावानां शक्तिर्ह्रासं च तत्कृतम्। अश्रद्धधानान्निःसत्त्वान् दुर्मेधान् हसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यद्दद्यौ हितममोघदृक्। चातुर्होत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकं वेददाद्यज्ञसन्तत्यै वेदमेकं चतुर्विधं। ऋग्यजुःसामोऽथर्वाख्या वेदश्चत्वार उद्धृताः इतिहासपुराणं च पञ्चमो वेद उच्यते। तत्रग्वेदधरा पैलः सामगो जयमुनिः कविः वैशम्पायन एवेको निष्णातो यजुषामुतः। अथर्वाङ्गिरसामासे सुमन्तुर्दारुणो मुनिः इतिहासपुराणानां पितामहौ महर्षणः। त एत ऋषयो वेदं स्वं स्वं व्यश्यन्ननेकधा शिष्यैः प्रशिष्यैः तच्छिष्यैर्वेदास्ते शाखिनो भवन्।
त एव वेदा दुर्मेधैर्धार्यन्ते पुरुषैर्यथा। एवं चकार भगवान् व्यासः कृपणवत्सलः। स्त्रीशूद्रद्विजबन्धूनां त्रयीण श्रुतिगोचरान्। कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम्। एवं प्रवृत्तस्य सदा भूतानां श्रेयसे द्विजाः। सर्वात्मकेनापि यदा नातुष्यद्धृदयं ततः। नातिप्रसीदद्धृदयः सरस्वत्यस्तटे शुचौ। वितर्कयन् विविक्तस्थः इदं प्रोवाच धर्मवित्। धृतव्रतेन हि मया छन्दांसि गुरवो नयः। मान्यता निर्व्यलीकेन गृहीतं चानुशासनं। भारतव्यपदेशेन याम्नायार्थस्य दर्शतः। दृश्यते यत्र धर्मादि स्त्रीशूद्रादिविरप्युत। तथापि बत मे देयो यात्मा चैवात्मना विभुः। असम्पन्न एवा भाति ब्रह्मवर्चस्य सत्तमः। किं वा भागवता धर्मा न प्रायेण निरूपिताः। प्रियाः परमहंसानां ता एव यच्युतप्रियाः। तस्यैवं खलमात्मानं मन्यमानस्य खिद्यतः। कृष्णस्य नारदोऽभ्यागात् आश्रमं प्रागुदाहृतं। तमभिज्ञाय सहसा पित्युत्थायागतं मुनिः। पूजयामास विधिवन्नारदं सुरपूजितम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोत्सवः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।